पौत्रस्य पौत्रिकानां मनवरालु सकुटुंब परिवार सभांगवानां आयुष्याभिवृद्ध्यर्थं मम सह कुटुंबानां संपूर्ण सकल फल व्याप्यर्थं अस्माकं क्षेम स्थैर्य वीर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम शिवरात्रि शिवपर्वदिन शुभ उत्सव शिव समये प्रदोषकाले उपासहित नागलिंगेश्वर स्वामी देवता अनुग्रह प्रसाद सिद्ध्यर्थं अस्मिन् निवासित ग्रामे सकल कार्य दिग्विजय प्राप्त्यर्थं मम ग्रामे विद्या आयु कीर्ति आरोग्य धनधान्य वस्तु व्यापार लाभता अर्थेन ग्रामे व्यापारस्थले सकल कार्य दिग्विजय प्राप्ति अर्थम ग्रामे शांति मम ग्रामे विद्या पक्षोत्सव मासोत्सव कल्याण अनुकूल्यता फल सिद्ध्यर्थं जन्मराशि जन्मनक्षत्र जन्मलग्न जन्मांश नामराशि नक्षत्र नामलग्न नामांश दुष्टग्रह अंतग्रह भूतग्रह सकलग्रह शाश्च ये महर्दशा अंतर्दशा प्राणदशा विदशा सूक्ष्मदशा अंतरांतरदशा स्थानेषु ध्यान महोत्सव शुभ समये सकल कार्य दिग्विजय सिद्ध्यर्थं विंशत् कोटि देवता विग्रह प्रसाद सिद्ध्यर्थं गणपति नवग्रह गौरी देवता अष्टदिक्पालक देवता उमा नागलिंगेश्वर स्वामी देवता उद्दिश्य सिद्ध्यर्थं संकल्पित ध्यान आवाहन आदि षोडश उपचार शिवतमोरदस्तस्य भागे नमः
सुदलां निर्गमाः अभिषन्दा भट्टमेनो हिरण्य विश्वावतिनो देवसो महाविलस्यं सुदाय नमस्तां समक्षरां समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतये सहस्रस्ताः नमः भारचन्द्राय नमः गजाननाय नमः अग्रगण्णाय नमः शूर्पकर्णाय नमः हेरम्भाय नमः नन्दपूर्वजाय नमः ओम सर्वसिद्धिप्रदाय कुमारगणेशाम्बिकाय नमः नामनामं स्वास्मराय नमः धूपमां भावयामि सात्यं त्रिवर्ति संयुक्तं वह्निना योगितं प्रियं गृहानमङ्गलं दीपं त्रैलोक्यं त्रिविरामः सत्यादीपं प्रयच्छामि देवाय परमात्मने अभिमाननरकाद्दूरादिभ्यर्ज्योति नमोऽस्तुते प्रतिष्ठति भवेदिभ्यै नानागन्धेषु किला आत्मने सर्वदेवानां धूपोऽयं प्रतिगृह्यतां गुग्गुलोपेदं सुगन्धं च मनोहरं धूपं दास्यामि हे देवगृहानगरेश्वरः ओम नत्याग्नि समिद्धते कविर्गृहामदिरिव हव्यवाजुह्वास्याः धूपमाग्रापयामि दीपाक्षादीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि महागणाधिपतये नमः निवेदनं समर्पयामि ओम योले अस्माकं देवो धर्मादिगोचरः तस्पर्धत्वरेण्यमुपास्महे ओम प्राणाय स्वाहा ओम ज्ञानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे नमः नैवेद्यं निवेदयामि नैवेद्यानां फलसहितलक्षणं समर्पयामि हिरण्यगर्भगर्भस्थं हेममेदं विभावनो अनन्तपुण्यफलदं मदशान्तिं परेच्छमे सुवर्णपुष्पदक्षिणां समर्पयामि नीलाननदीपम् ओम हिरण्यपात्रं मदो पूर्णं ददार्मदव्योधानेति एकदा ब्रह्मोपहारति एकदैव यजमानः आयुष्ठेजो दधाति आवहन्ते विदधाना कुर्बाणानीलमात्मनः वादानं शिवमगामच्च अन्नपानेति सर्वदा धूमे श्रियामावः आयामा परिपातया जय गणेश जय गणेश पाहि मां जय गणेश श्री गणेश रक्ष मां श्री गणेश पाहि मां जय गणेश रक्ष मां आनंदमंगल नीराजनदीपं दर्शयामि शुद्ध आचमनं समर्पयामि नमस्करोमि हर नमः पार्वती सुतये हर हर महादेव हर शुभो शंकर भगवान की गजानन भगवान की रक्षाबंधन देवता स्वस्ति पुण्याः वाचन मंत्र पठनं करिष्ये కార్యక్రమం ఇప్పుడే మొదలు పెట్టాము కళ్యాణ మహోత్సవ ఈ శుభ సమయం నందు మహాశివరాత్రి సమయం నందు ఇప్పుడే విఘ్నేశ్వరుని పూజ అయినది కాబట్టి వచ్చినటువంటి దంపతులు ఉదయం కంకణాలు కట్టుకున్న వాళ్ళు ఉంటే మళ్ళీ కట్టుకోవాల్సిన అవసరం లేదు లేని వాళ్ళు ఇప్పుడు రక్షాబంధన ధారణ చేయండి అనేన రక్షా సూత్రం ధారయిష్యే ఓం నమోస్తు సర్వేభ్యో ఏకేభ్యో సమీమనో అంతరిక్షే अंतरिक्षेभ्यो दिवसेभ्यो नमो नमः रक्षासूत्रं धारयिष्ये अनेन स्वस्ति पुण्याः वाचनं करिष्ये ओम जो पृथिवी च नैपुण्यविमक्षितां प्रपदानामभिः मन्त्रावृत्यदक्षिणोत्तरभूं पुष्याः ओम पोषकयः सम्पदन्ते सोमेन सह राज्ञा स्वस्ति ब्राह्मणं प्रातिं वारणामसे अभिवस्त्रास्वसनान्यरुषावेधेनः सुदुगाः पूयमानः चन्द्रपृथ्वेन हिरण्य विश्वावतिनो देवसो महा ओम शुभावते श्रीरामर्मविगाहरे अभिद्रोणा कनिकरदो इमं मे एकं मे देवने सरस्वती असंज्ञावरमुदे तस्याजीयेष्णिया शिशोमया तद्वारां तुरादर्शानित्यमुष्टाङ्गरीहिणी ईश्वरेण सर्वभूतानां तान्वो वक्फये श्रियं याः परे नीत्याः फला पुष्पायास्तपुष्पिनी बृहस्पति प्रसोदास्तानो मञ्चन्तगं वसः काण्डरोहन्ति परुषपरि देवानुयोमे तत्रसहस्रेण साधे ओम अश्वत्थेवो शितम्बन्नेव वसतिष्कुला सनैरसनबलपूरुषं ओम पूर्णादर्पीपरावनसुपूर्णपुनरावदा वस्तेन विघ्नेनामहं विषमोर्ध्वं षडक्वरो तत्त्वायामि शुभस्यवर्णस्तिष्ठुवर्ण आवाहनेन योगः तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः मानवर्णेयमोद्योषं समान आयु प्रमोजिः भूवर्णमावाहयामि भुवर्णमावाहयामि सुभवर्णमावाहयामि भूर्भवस्ववर्णाय नमः कलशेषलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भारामाभ्यां नमः मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव सर्वदेवो
पुरुषमन्दिरस्याध्याय दक्षिणेन पादेन स्वर्णपूर्णवर्यन्तायित्वा आशय प्रार्थयने प्रार्थना आह रीतसत्या आशय सत्तो दीर्घानागानज्योतिः श्रीविष्णुराजतेनाय प्रवाहेन पुण्यं पुण्याः दीर्घमायुरस्तु शिवाः प्रसन्नो सौरस्यमस्तु अक्षरञ्जारिष्पञ्जास्तु गन्धां पान्तु सौमङ्गल्यञ्जास्तु अक्षरां पान्तु आयुष्यमस्तु पुष्पाणि पान्तु सौशीलमस्तु ताम्बूलानि पान्तु ऐश्वर्यमस्तु दक्षिणां पान्तु बहुदेयञ्जास्तु यज्ञपदर्वैरेन्द्रियागमकर्मारम्भा शुभारम्भा प्रवर्तन्ते अभमोङ्गारमानि कृत्वा लोकेश्वरामाश्रितपरिज्ञानविद्धारः पवित्रविद्धारः पुण्यपुण्याः मायिष्ये भद्रग्रन्थे विष्णुयामदेवा ब्रह्मश्रीवान् शरीरित्रा Amin.